वगनानानां नारद वरिष्ठ विश्वामित्र पराशिवरात्रि वाल्मीकि गौतम भुगव्याधि महर्षीणां सीता अरुन्धति हर्य द्रौपदी तारा मंदोदरी दमयंतारी महापतिव्रतानां हरचंडकात्य वीर्य रघु रघु दिलीपकारि पुण्य पुरुषाणां गंगा नर्मदा तुंगभद्रा मालापहारी कृष्णवेणी गोदावरी भीमरत्यादि महानदीनां जम्बु निम्बु कदम्ब चूतक क्रमक नारिकेल कज्रदाद्यारिमि फलवृक्षाणां पुन्नाग जाति फलकल चंपक मल्लिका माधि मालत्यादि महाकुसुमानानां कस्तूरि कुङ्कुमागर गोचर गोरोचरादि सुगन्धानानाम् अपरिमित कनक कलश कन्यका गृहमेधि गणेश्वर वीणादिश्राव्य मेघध्वनीनाम् अयोध्याकाशी पुरुषोत्तम रामेश्वरादि पुण्यनगरीणां श्रीशैल विष्णु हिमाचल गोवर्धन कैलासादि महाशैलानां मीमांस व्याकरण न्याय वैशेषिक सांख्य योगादि शस्त्राणां ऋग्यजुस्साम अथर्वण चतुर्वेदानां लग्न हो त्रिंशांश त्रिंशदंशानाम् अनुकूल्यमस्तु। सर्वे शुभाशोभना एतत् मुहूर्तं सुतिथिं सुवारं सुनक्षत्रं सुयोगं सुकरणं सुचन्द्रताराबलं कुर्वन्तु। अस्य श्रीदेवदेवस्य दिव्यकल्याण महोत्सवे अस्मिन् मुहूर्ते ग्रह नक्षत्रे सुनक्षत्र शुभ एकादश स्थान फलद भवन्तो अब्रुवन्तो गतिमन ब्रुवन्ते राजा वरुण ब्रुवन्तो बृहस्पतिः। अयं महोत्सवोस्तु तस्य महोत्सवादिने सूर्यादीनां नवानां ग्रहाणाम् आनुकूल्यताबलसिद्धिरस्तु। तथास्तु। भोजना भोजमान शोभन शोभमान कल्याणः अखंड सौभाग्य प्रसाद सिद्ध्यर्थं सुवर्ण मांगल्य गौरी देवता प्रीत्यर्थं मांगल्य गौरी पूजनं करिष्ये। विष्णवे नमः।